नामधेयस्यः तुमलदयाकररेड्डी नामधेयस्यः लक्ष्मीस्वरूपस्यान्द्ररत्नी कविता नामधेयस्यः सः कुटुम्बस्य चरुकुलगोत्रोद्भवस्यः दत्तं लिङ्गारेड्डी नामधेयस्यः दत्तनरत्नी लक्ष्मी नामधेयस्यः कुमरुलगोत्रोद्भवस्यः अरविन्दरेड्डी नामधेयस्यः धनपत्नी अरुणा नामधेयस्यः सः कुटुम्बस्य उत्पलगोत्रोद्भवस्यः जगन्मोहन राव नामधेयस्यः धनपत्नी सुहासिनी नामधेयस्यः सः कुटुम्बस्य कोडुगोत्रोद्भवस्यः सरसानि देवेन्द्ररेड्डी नामधेयस्यः सुधाराणी नामधेयस्यः सः कुटुम्बस्य कोडुगोत्रोद्भवस्यः कल्लोल तिरुपतिरेड्डी नामधेयस्यः श्रीशा नामधेयस्यः सः कुटुम्बस्य चनगिलगोत्रोद्भवस्यः सुनीलरेड्डी नामधेयस्यः कृति नामधेयस्यः सः कुटुम्बस्य आश्रमसुगोत्रोद्भवस्य ओम प्रगत्यै नमः ओम जगत्यै नमः ओम विद्यायै नमः ओम सर्वभूतहितप्रदायै नमः ओम श्रद्धायै नमः ओम विभूत्यै नमः ओम सुरभ्यै नमः ओम परमात्मिकायै नमः ओम वाजै नमः ओम पद्मालयायै नमः ओम पद्मायै नमः ओम शुचयै नमः ओम स्वाहायै नमः ओम शुभायै नमः ओम शुभायै नमः ओम धान्यायै नमः ओम हिरण्मयै नमः ओम लक्ष्मै नमः ओम नित्यपुष्टायै नमः ओम विभावर्यै नमः ओम आदित्यै नमः ओम दीप्त्यै नमः ओम दीप्तायै नमः ओम वसुधायै नमः ओम वसुधारण्यै नमः ओम कमलायै नमः ओम कान्तायै नमः ओम कामाक्ष्यै नमः ओम क्रोधसंहरायै नमः ओम अनुग्रहप्रदायै नमः ओम बुद्ध्यै नमः ओम अनघायै नमः ओम हरिवल्लभायै नमः ओम अशोकायै नमः ओम अमृतायै नमः ओम दीप्तायै नमः ओम लोकशोकविनाशिन्यै नमः ओम धर्मनीयायै नमः ओम करुणायै नमः ओम लोकमात्रे नमः ओम पद्मप्रियायै नमः ओम पद्महस्तायै नमः ओम पद्माक्षयै नमः ओम पद्मसुन्दर्यै नमः ओम पद्मोद्भवायै नमः ओम पद्ममोक्षै नमः